ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायाम् आत्मज्ञाने ब्रह्मज्ञाने या धर्मलक्षणस्य अतिव्याप्तिरासीत् तस्याः वारणार्थं वेदबोध्यत्वस्य वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण अबोध्यत्वे सति वेदबोध्यत्वमिति परिष्कारः कृतः। इदञ्च वेदान्तमतमाश्रित्य उक्तम्। वेदान्तमते मोक्षो नाम ब्रह्मविषयकसविलास अज्ञाननिवृत्तिः एवम् आसीत्। तज्जनकत्वं ब्रह्मज्ञानस्य लोकसिद्धम् इत्येवम् उक्तमासीत्। इदानीं यदापि प्रपञ्चस्य इति न्यायमतानुरोधेन अतिव्याप्तेः कथं वारणं कर्तुं शक्यते इत्येवं वक्तुं व्याख्यानम् उच्यते। एवं मुख्यसिद्धान्तभूतम् अज्ञाननिवृत्तिरूपमोक्षप्रतिपादकम् अद्वैतशास्त्रमाश्रित्य दत्ताम् आपत्तिं परिहृत्य नैयायिकमते तां परिहर्तुम् उपक्रमते यदापि प्रपञ्चस्य सत्यत्वेनेति। मुख्यसिद्धान्तः कः इति चेत् अद्वैतसिद्धान्तः एव। तादृशमुख्यसिद्धान्तभूतम् मोक्षप्रतिपादकम् अद्वैतशास्त्रमाश्रित्य अयमेव मुख्यः सिद्धान्तः उपनिषदां तात्पर्यविषयीभूतः अस्ति। किमिति अज्ञाननिवृत्तिरूपमोक्षप्रतिपादकम् अद्वैतशास्त्रम् आश्रित्य पूर्वम् आपत्तिर्दत्ता सा च वारिता परिहृता च। पुनः नैयायिकमते तां परिहर्तुम् उपक्रमते। नैयायिकमते अन्यथा निरूपणमस्ति इति कृत्वा पुनः तन्निरूपणं कृत्वा दोषः वार्यते इति तद्वक्तुं यदापि प्रपञ्चस्य सत्यत्वेन इत्याद्यारब्धम्। तन्मते जगतः मिथ्यात्वं नाभ्युपेयते किन्तु सत्यत्वमेव। नैयायिकमते जगतः मिथ्यात्वं न स्वीक्रियते अपि तु सत्यत्वमेव। घटः सन्नेव अस्ति इत्येवं रीत्या सत्यत्वमेव अस्ति। अत एव आह न अज्ञानकार्यत्वमिति। यदि अज्ञानकार्यत्वं स्यात् तर्हि मिथ्यात्वं तत्र अङ्गीकर्तुं शक्यते स्म। परन्तु इदानीम् अज्ञानकार्यत्वम् अस्य नास्ति, परन्तु सत्यत्वमेव स्वीक्रियते इत्येवम्। एकविंशतिदुःखेति तत्र मोक्षश्च एकविंशतिदुःखध्वंसादिरूपः तत्त्वज्ञानजन्यः इत्यस्ति। एकविंशतिदुःखानि कानि इति उच्यते। शरीरं, षडिन्द्रियाणि, षड्विषयाः, षड्बुद्धयः, सुखं दुःखं च इति दुःखान्येकविंशतिः। शरीरम् अपि एकं दुःखम्। अत्र दुःखपदेन साक्षात् परम्परया वा दुःखसम्बन्धः येषामस्ति तेषां सर्वेषामपि ग्रहणं कृतमस्ति। दुःखमपि एकं दुःखं तद् साक्षात् दुःखमेव अस्ति। अन्येषां सर्वेषां दुःखजनकत्वम् अस्ति इति कृत्वा दुःखत्वव्यवहारः अस्ति। शरीरमपि दुःखं जनयति। तत्र वार्धक्यादिषु शरीरानुरोधेन दुःखं जायते। कदाचित् अन्यत्र लग्नं चेदपि पुनः दुःखं भवति। शरीरे व्यथा अस्ति इत्येवं रूपेण दुःखजनकत्वं शरीरस्य अस्ति। षडिन्द्रियाणि प्रसिद्धानि चक्षुरिन्द्रियं, घ्राणेन्द्रियं, रसनेन्द्रियं, त्वगिन्द्रियं, अनन्तरं मन इन्द्रियम् इत्येवं षडिन्द्रियाणि, पञ्च बाह्येन्द्रियाणि, एकम् आन्तरिकम् इन्द्रियम् इत्येवं षडिन्द्रियाणि। तेषामपि दुःखजनकत्वमस्ति। यदा विषयः अस्माकं कृते अनपेक्षितः इति भाति सः विषयः तेन इन्द्रियेण यदि विषयीकृतः तर्हि इन्द्रियानुरोधेन दुःखं भवितुमर्हति इत्येवम्। अतः षडिन्द्रियाण्यपि दुःखजनकानि वर्तन्ते। अनन्तरं षड्विषयाः तत्तदिन्द्रियग्राह्याः विषयाः रूपं, रसः, गन्धः, स्पर्शः, शब्दः, ज्ञानेच्छासुखादयः। रूपं चक्षुरिन्द्रियस्य विषयः, रसः रसनेन्द्रियस्य विषयः, गन्धः घ्राणेन्द्रियस्य विषयः, स्पर्शः त्वगिन्द्रियस्य विषयः, शब्दः श्रोत्रेन्द्रियस्य विषयः, ज्ञानम् इच्छासुखं दुःखं कृतिः इत्येवं ये विषयाः भवन्ति, रागः द्वेषः इत्येवं ते विषयाः मन इन्द्रियस्य। इमे विषयाः अपि कदाचित् दुःखं जनयन्ति। इदानीम् अन्यः कश्चन गन्धः अस्ति असुरभिगन्धः। तद्वशात्
सः बहु अनुभूयमानः अस्ति इति कृत्वा तत्र दुःखं भवति। इत्येवं रीत्या विषयानुरोधेनापि दुःखं भवति इति विषयाणां दुःखजनकत्वात् दुःखत्वव्यवहारः। षड्बुद्धयः तत्तदिन्द्रियजन्यज्ञानानि चक्षुरिन्द्रियजन्यं चाक्षुषं ज्ञानं, रसनेन्द्रियं जन्यं रासनं ज्ञानम्, अनन्तरं घ्राणेन्द्रियजन्यं घ्राणजं ज्ञानं, त्वगिन्द्रियजन्यं स्पार्शनं ज्ञानं, श्रोत्रेन्द्रियजन्यं श्रोत्रजं श्रौत्रं ज्ञानं, मन इन्द्रियजन्यं मानसं ज्ञानमित्येवं षड् ज्ञानानि इमानि ज्ञानान्यपि कदाचित् दुःखं जनयन्ति पूर्वोक्तया रीत्या। तत्तद् अनिष्टविषय अवगाहकानि ज्ञानानि दुःखं जनयन्ति इति तेषां दुःखजनकत्वमस्ति बुद्धीनाम्। इत्येवं संख्याकानि दुःखानि सञ्जातानि शरीरमेकं, षडिन्द्रियाणि आहत्य 7, षड्विषयाः 13, षड्बुद्धयः 29, सुखं दुःखम् इत्येकविंशतिः। सुखमपि दुःखं जनयति। कथम् इति चेत् कदाचित् इदं सुखं समाप्स्येत इति सुखसद्भावेपि सुखसमाप्तिं मनसि निधाय इदं सुखमेव न्यूनीभूतं सुखमस्ति इत्येवं दुःखं जायते। दुःखं स्वयं दुःखमेव अस्ति इति कृत्वा एतेषां सर्वेषामपि दुःखत्वव्यवहारः इत्येकविंशति दुःखानि वर्तन्ते। तेषां सर्वेषां नाशः एव मोक्षः इत्युच्यते। आत्यन्तिकः दुःखध्वंसः अपवर्गः। अपवर्गो नाम मोक्षः। आत्यन्तिकः दुःखध्वंसः। अत्यन्ततया लवलेशतः अपि इदानीम् अवशेषो नास्ति दुःखस्य इत्येवं सम्पूर्णानां दुःखानां नाशः, समग्रतया नाशः एव अपवर्गः। यदाहुः दुःखध्वंसं गौतमो मोक्षमाह। गौतममते नाम न्यायमते दुःखध्वंसः एव मोक्षः। सः दुःखध्वंसमेव मोक्षम् आह गौतमऋषिः। एवं प्रमाणान्तर अगम्यत्वादिति तत्र तदा मोक्षजनकत्वस्य प्रमाणान्तर अगम्यत्वादित्यस्ति। तत्र प्रमाणान्तर अगम्यत्वं निरुक्तरीत्या वेदबोध्यत्वस्य निर्वचनेपि आत्मज्ञाने धर्मत्वम् अतिप्रसक्तमेव इति भावः। निरुक्तरीत्या स्वातन्त्र्येण वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण अबोध्यत्वे सति वेदबोध्यत्वं यस्मिन् इष्टसाधनत्वे अस्ति तादृश इष्टसाधनत्वं धर्मस्य रक्षणम् इत्येवं परिष्कारः क्रियते चेदपि इति निरुक्तरीत्या वेदबोध्यस्य निर्वचनेपि आत्मज्ञाने धर्मत्वम् अतिप्रसक्तमेव। यतोहि एतादृश एकविंशति दुःखध्वंसजनकत्वं यत् आत्मज्ञानस्य अवधारितं तत् प्रमाणान्तरेण नैव ज्ञातमस्ति। वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण नैव ज्ञातमस्ति, वेदेनैव ज्ञायते इति स्थितिः। अतः तत्र अतिप्रसक्तिरस्त्येव। प्रमाणान्तरेण इदं न ज्ञायते इत्येवम्। अतस्तद्वारणाय आह विधिबोधितत्वं देयम् इत्येवं। तत्र धर्मत्वपरिहारार्थं वेदबोधितत्वं विहाय विधिबोधितत्वं देयम् इत्येवमस्ति ग्रन्थः। विधिबोधितत्वमिति इष्टसाधनत्वे धनं दीयते। विधिपदघटितं धर्मत्वं निर्वाच्यम् इति भावः। अतः विधिपदघटितमेव धर्मत्वमत्र वक्तव्यं। तावतापि कथं तद्वारणम्? अतः विधिबोधितत्वं दीयते चेत् वारणं कथं भवति इत्येवं जिज्ञासायाम् उक्तं। ज्ञानस्य प्रमाणवस्तुपरतन्त्रत्वेन इति ग्रन्थः। अतः ज्ञानस्य प्रमाणवस्तुपरतन्त्रत्वेन इत्येवं। प्रमाणेति चक्षुरादिप्रमाणपरतन्त्रं ज्ञानं। प्रमाणशब्देन चक्षुरादिप्रमाणं ग्राह्यं। प्रमाणवस्तुपरतन्त्रमित्यस्य व्याख्यानं। चक्षुरादीनि यानि प्रमाणानि तत्परतन्त्रं ज्ञानं तदनुरोधेन ज्ञानं जायते इत्येवं। किञ्च यथा वस्तु जायमानत्वात् ज्ञानं वस्तुतन्त्रं न पुरुषतन्त्रं। वस्तु यथा अस्ति तथा प्रमाणं यथा उपस्थापयति तथा तत्र ज्ञानं भवति। अतः यथा वस्तु अनतिक्रम्य ज्ञानं जायते इति वस्तुतन्त्रं ज्ञानं न पुरुषतन्त्रम्। उपासनादि तु पुरुषेण कर्तुम् अकर्तुम् अन्यथा कर्तुं वा शक्यम्। अतः तत्र पुरुषप्रयत्नः सार्थकः। उपासनादिकं यद्वर्तते तत्र तथा नास्ति। पुरुषेण कर्तुमपि न शक्यते, नापि कर्तुं शक्यते। कृत्या साधयितुमपि शक्यते,
तूष्णीमुपविश्य अकर्तुमपि शक्यते। यद् यथा उक्तं तद् अन्यथापि कर्तुं शक्यते इति पुरुषप्रयत्नः तत्र अपेक्षते एव। इति पुरुषतन्त्रम् उपासनादिकं यद्वर्तते तत्सर्वं पुरुषतन्त्रमस्ति। पुरुषानुरोधेन तस्य उत्पत्तिः, अन्यथा भावः, अनुत्पत्तिः इत्येवं सर्वं वक्तुं शक्यते। ज्ञानं तथा न भवति इत्येवम्। अतः शक्यम्। अतस्तत्र पुरुषप्रयत्नः सार्थकः। उपासनादिविषयेषु पुरुषप्रयत्नः सार्थकः। ज्ञाने तावत् पुरुषप्रयत्नो नास्ति इत्येवम्। तदा प्रवर्तनाविषयत्वाभावादिति। उपासनादिषु प्रवर्तनाविषयत्वं वक्तुं शक्यते, यतोहि पुरुषप्रयत्नः तत्र अस्ति। अत्र तु तथा नास्ति इति कृत्वा प्रवर्तनाज्ञानं न विषयीकरोति। अतः प्रवर्तनाविषयत्वाभावात्। यदा तदा इति मतमपि प्रामाणिकम् इत्यनेन अरुचिः सूचिता। यदा न अज्ञानकार्यत्वं मोक्षश्च एकविंशतिदुःखध्वंसादिरूपः तत्त्वज्ञानजन्यः, तदा मोक्षजनकत्वस्य प्रमाणान्तर अगम्यत्वात् यदा तदा इति शब्दप्रयोगः कृतः इति मतमपि प्रामाणिकम्। अस्य मतस्य प्रामाण्यं यदि स्वीक्रियते इत्येवं शब्दप्रयोगस्तत्र कृतः। एतादृशशब्दप्रयोगेन अरुचिः सूच्यते न्यायमते। तद्बीजं तु दूषण असहत्वम्। अत्र दूषणमेव अनेकानि दूषणानि वक्तुं शक्यन्ते। दूषणस्य वारणमेव कर्तुं न शक्यते अस्मिन् पक्षे इत्येवं रीत्या दूषणासहत्वं। तच्च भगवत्पादैः शारीरकभाष्ये विस्तरेण प्रतिपादितं। भगवत्पादैः शङ्कराचार्यैः शारीरकभाष्ये ब्रह्मसूत्रभाष्ये न्यायमतस्य एकविंशतिदुःखध्वंसरूपमोक्षस्य अङ्गीकरणं न युक्तमित्येवं विस्तारेण प्रतिपादितं। विस्तरभयान्नेह तन्यते तत्तु ततः एव अवगन्तव्यम्। तस्य विशेषतः निरूपणं न क्रियते। रुचिः कीदृशी अरुचिरस्ति इत्येवं विशेषतः निरूपणं न क्रियते। ब्रह्मसूत्रभाष्यानुरोधेनैव तत्सर्वं ज्ञेयमित्यभिप्रायः। इत्येवं वेदबोध्यत्वस्य परिष्कारं कृत्वा तत्र वेदान्तमतानुरोधेन ब्रह्मज्ञाने अतिव्याप्तिर्वारिता। न्यायमतानुरोधेन विधिबोधितत्वमिष्टसाधनत्वे दत्त्वा अतिव्याप्तिर्वारयितुं शक्यते इत्येवम् उक्तम्। अत्र एकः अंशः त्यक्तः आसीत् प्राक्कक्षायां। स्वातन्त्र्येण अबोध्यत्वमिति स्वातन्त्र्यशब्दस्य का अपेक्षा इति चेत् तत्र केचन अंशाः वेदेन प्रतिपादिताः एव स्मृत्यापि प्रतिपादिताः भवन्ति। यथा कल्पसूत्रादौ ज्योतिष्टोमयागस्य स्वर्गजनकत्वम् उक्तमेव अस्ति। यागानाम् अपि स्वर्गादिजनकत्वं तत्र कल्पसूत्रादिषु उक्तमेव भवति। अयमंशः वेदेनैव सिद्धः अस्ति। इदानीं वेदातिरिक्तप्रमाणेन अबोध्यत्वे सति वेदबोध्यत्वम् इष्टसाधनत्वे यदि विशेषणं दीयते, वेदातिरिक्तप्रमाणं कल्पसूत्रादिकं स्मृत्यादिकं तादृशकल्पसूत्रेण श्रौतसूत्रेण इष्टसाधनत्वं बोध्यते एव। ज्योतिष्टोमादिगतमिष्टसाधनत्वं वेदातिरिक्तप्रमाण न ज्ञातुं शक्यते एव इति कृत्वा ज्योतिष्टोमयागस्यैव दर्शपूर्णमासयागादीनामेव धर्मत्वं न स्यात्। यतोहि वेदातिरिक्तप्रमाणेन अबोध्यत्वे सति वेदबोध्यत्वं यस्मिन् इष्टसाधनत्वे अस्ति तादृश इष्टसाधनत्वं वक्तव्यम्। इदानीं वेदातिरिक्त कल्पसूत्रादिप्रमाणेन इष्टसाधनत्वं ज्ञातुं शक्यते। प्रमाणेन बोध्यत्वमेव इष्टसाधनत्वे ज्योतिष्टोमादिगत इष्टसाधनत्वे अस्ति इति कृत्वा ज्योतिष्टोमस्य धर्मत्वं न स्यात्। अतः स्वातन्त्र्येण इति पदं दत्तं। कल्पसूत्रं स्वतन्त्रतया प्रमाणं नास्ति, अपि तु वेदमूलकतयैव प्रमाणम्। चक्षुरादीनि प्रमाणानि स्वतन्त्रतया प्रमाणानि भवन्ति। तथा कल्पसूत्रादीनां स्मृतिग्रन्थानां स्वातन्त्र्येण प्रामाण्यं नाङ्गीक्रियते, वेदमूलकतयैव प्रामाण्यम्। अतः यद्यपि वेदातिरिक्तकल्पसूत्रादिप्रमाणेन बोध्यत्वमिष्टसाधनत्वे अस्ति चेदपि स्वातन्त्र्येण अबोध्यत्वं वक्तुं शक्यते। स्वातन्त्र्येण तेन सः अंशः न बोध्यते, अपि तु वेदमूलकतयैव बोध्यते इत्येवं ज्योतिष्टोमादिषु तत्र अव्याप्तिवारणार्थं कदाचित् असम्भवो वा, यतोहि सर्वोऽप्यंशः तत्तत्कल्पसूत्रेषु उक्तः एव भवति इत्यसम्भवः एव स्यात्।
तादृश असम्भवः वा अव्याप्तिर्वा वारणार्थं स्वातन्त्र्येणीति पदं दत्तम् इत्येवम् अयमंशस्त्यक्तः आसीत्। इदानीं सः अंशः द्रष्टः इत्येवं रीत्या वारणं कर्तुं शक्यते इति निरूपितम्। इदानीं पूर्वं ब्रह्मज्ञानस्य आत्मतत्त्वज्ञानस्य धर्मत्वं नास्तीत्यभिप्रेत्य अतिव्याप्तिरुक्ता। आत्मतत्त्वज्ञानस्य यदि धर्मत्वं नास्ति तर्हि लक्षणम् अतिव्याप्तं भवति, परिष्कारः तत्तन्मतभेदेन कर्तव्यः स्यात्। परन्तु यदि तस्य धर्मत्वम् इष्यते तर्हि लक्षणस्य अतिव्याप्तिरित्यादिकं वक्तुं न शक्यते। वस्तुतः तस्य धर्मत्वम् इष्यते एव, यतोहि तत्र प्रमाणमपि वर्तते। तर्हि पूर्वोक्तपरिष्कारः अनपेक्षितः इत्यभिप्रायेण वस्तुतस्तु इति ग्रन्थः आरब्धः। अयं तु परमो धर्मो वस्तुतस्तु अयं तु परमो धर्मो यद्योगेनात्मदर्शनम् इत्यादौ ज्ञानेऽपि धर्मशब्दप्रयोगात् तस्य धर्मत्वेऽपि न क्षतिः। अयं तु परमः धर्मः यद् योगेन आत्मदर्शनं, दर्शनमित्यस्य ज्ञानमित्यर्थः। यत् योगेन आत्मज्ञानमस्ति, योगजन्यं यद् आत्मज्ञानमस्ति, आत्मदर्शनमस्ति, इदम् आत्मदर्शनं परमः धर्मः अस्ति इत्येवं स्मृतौ उक्तमस्ति। तर्हि धर्मत्वम् अस्ति चेदेव परमधर्मत्वं वक्तुं शक्यते, तेन धर्मत्वमस्ति इति ज्ञातुं शक्यते। अतः ज्ञानेऽपि धर्मशब्दप्रयोगात् तस्य धर्मत्वेऽपि न क्षतिः। अतः धर्मत्वाङ्गीकारेऽपि श्रमः एव नास्ति, धर्मत्वम् अङ्गीकर्तुं शक्यते एव। न च तत्रत्य दर्शनशब्दः ध्यानपरः। आत्मदर्शनमित्यत्र दर्शनशब्दः यः अस्ति सः ध्यानपरः भवतु। आत्मध्यानं यदस्ति, मानसिकी क्रिया, आत्मध्यानं यद्वर्तते सः परमः धर्मः। ध्यानं तु मानसिकमस्ति इति कृत्वा, मानसिकं नाम तत् सम्पादयितुं शक्यते, कृत्या सम्पादयितुं शक्यते इति कृत्वा प्रवर्तनाविषयत्वं ध्याने वक्तुं शक्यते। अतः अत्र दर्शनशब्देन ध्यानं विवक्षितं भवतु इति न च शङ्क्यं। न च तत्रत्य दर्शनशब्दः ध्यानपरः। तथा सति ज्ञानस्य धर्मत्वं नोक्तं भवति, अपि तु ध्यानस्य धर्मत्वम् उक्तं भवति इत्येवं जिज्ञासायां प्रश्नः। लक्षणायां प्रमाणाभावात् दर्शनशब्दस्य दृशि प्रेक्षणे इति धातुः नाम ज्ञानपरः धातुः अस्ति। परन्तु इदानीं ध्यानम् इत्यदि अर्थः स्वीक्रियते तर्हि तत्र लक्षणा स्यात्। अतः अत्र अस्मिन् वाक्ये लक्षणा अस्ति इत्यत्र किञ्चित् प्रमाणं नास्ति। लक्षणायां किं स्यात्? अन्वयानुपपत्तिः प्रमाणं स्यात्, अथवा तात्पर्यानुपपत्तिर्वा प्रमाणं स्यात्। अत्र अन्वयः अनुपपन्नः इति नास्ति, अन्वयः उपपन्नः एव। तात्पर्यं तु प्रमाणान्तरेण ध्यानपरत्वे तात्पर्यमिति तु निश्चेतुं न शक्यते इति कृत्वा लक्षणायां किञ्चित् प्रमाणं नास्ति। किञ्च पूर्वोक्तरीत्या प्रवर्तन अविषयत्वमेव दर्शनशब्दस्य ध्याने लक्षणा भवति इति प्रमाणमिति कदाचित् वक्तुं शक्यते। कः आशयः? यदि दर्शनस्य ज्ञानपरत्वम् अङ्गीक्रियते, दर्शनशब्दस्य ज्ञानम् इत्यर्थः यदि स्वीक्रियते, तर्हि ज्ञानस्य धर्मत्वम् अनेन श्लोकेन उक्तं भवति। अयं तु परमो धर्मः इत्यनेन ज्ञानस्यापि धर्मत्वम् उक्तं भवति। धर्मत्वं चेत् विधिबोधित वेदबोधित इष्टसाधनत्वम् इत्यादि वक्तव्यं। ज्ञाने तु प्रवर्तनाविषयत्वं न स्वीक्रियते इति पूर्वमुक्तं। तर्हि तत्र पुरुषस्य प्रवृत्तिः वक्तुं न शक्यते। पुरुषप्रवृत्तिः यदि न सम्भवति तर्हि प्रवर्तनाविषयत्वमपि वक्तुं न शक्यते। तर्हि धर्मत्वं कथं वक्तुं शक्यते? अतः एवं, परन्तु धर्मत्वमुक्तं। तस्मादेव तत्र दर्शनशब्दस्य ध्यानपरत्वं भवतु। इदानीं प्रवर्तनाविषयत्वं ध्यानरूपक्रियायां स्वरसतः वक्तुं शक्यते किल? इदमेव प्रमाणं भवति किल इति यदि उच्यते तर्हि अग्रे उक्तं ध्याने चित्तवृत्तिनिरोधरूपमुख्ययोगजन्यत्व असम्भवाच्च। तत्र योगेन आत्मदर्शनमित्यस्ति, नाम योगजन्यम् आत्मदर्शनमित्यर्थः। योगशब्दस्य कः अर्थः इति चेत् चित्तवृत्तिनिरोधः। चित्तम् आन्तरिकं करणं, तस्य या वृत्तिः अस्ति, विषयानुरोधेन वर्तनमस्ति, चित्तस्य वृत्तिः, तस्य वृत्तिपदार्थस्य निरोधः एव मुख्यः योगः अस्ति। योगेन इत्यत्र योगशब्दस्य चित्तवृत्तिनिरोधः।
सूत्रमेव अस्ति पातञ्जले योगसूत्रे द्वितीयं सूत्रमस्ति योगश्चित्तवृत्तिनिरोधः इत्येवम्। अतः तादृशचित्तवृत्तिनिरोधरूपः यः मुख्यः योगः तज्जन्यत्वं ध्याने नास्ति असम्भवाच्च। तो हि तादृशध्यानं योगजनकमस्ति। ध्यानानुरोधेन चित्तवृत्तिनिरोधो भवति। जन्यः यः योगः ध्यानजन्यः यः योगः सः कथं ध्यानं जनयितुं प्रभवति न शक्यते इति कृत्वा मुख्यः यः योगः चित्तवृत्तिनिरोधरूपः तज्जन्यत्वं ध्याने वक्तुं न शक्यते, आत्मज्ञाने तु वक्तुं शक्यते। अतः तदसम्भवाच्च। अतः लक्षण स्वीकर्तुं प्रमाणं नास्ति इत्युक्तम् अन्यत् किञ्चिदेवं किञ्चित् प्रमाणमुन्नीयते चेदपि अन्वयः अनुपपन्नः भवति, अत्र बाधितार्थः स्यात्। तर्हि अत्र यदि आत्मदर्शनस्य आत्मज्ञानस्यापि धर्मत्वं स्वीक्रियते तर्हि एतत् कथं ब्रह्ममीमांसायाः पूर्वमीमांसातः वैलक्षण्यं कथं वक्तुं शक्यते इति जिज्ञासायाम् उच्यते। उपासनादिवच्च ज्ञानस्य धर्मत्वेपि ब्रह्मणः वेदबोधितश्रेयस्त्वावच्छिन्नसाधनताकत्वाभावेन धर्मत्व अभावात् धर्ममीमांसातः ब्रह्ममीमांसायाः भेदोपपत्तिः। ज्ञानस्य धर्मत्वं कथं स्यात् इति प्रश्नस्तु अवशिष्यते प्रथमतः। यतो हि पूर्वमुक्तं ज्ञानस्य धर्मत्वं प्रवर्तनाविषयत्वं नास्ति इति कृत्वा धर्मत्वं वक्तुं न शक्यते इति तदर्थमुक्तम्। उपासनादिवच्च ज्ञानस्य धर्मत्वेपि यथा उपासनादिषु धर्मत्वं स्वीक्रियते तद्वत् इदं ज्ञानं तत्र योगादिना साध्यमस्ति इति कृत्वा तत्र प्रवर्तनाविषयत्वं वक्तुं शक्यते। प्रमाणवस्तुपरतन्त्रं ज्ञानम् इत्यपेक्षया इदञ्च प्रयत्नेन साध्यं भवति आत्मज्ञानम्। अतः उपासनादिषु यथा प्रवर्तनाविषयत्वं वक्तुं शक्यते तद्वत् अस्मिन् तत्त्वज्ञानेपि धर्मत्वम् अङ्गीकर्तुं प्रवर्तनाविषयत्वं सम्भाव्यते, विधिविषयत्वादिकं सम्भाव्यते इति धर्मत्वम् अङ्गीकर्तुं शक्यते चेत् पुनः अयं प्रश्नः अवतिष्ठते पूर्वमीमांसायाः उत्तरमीमांसातः भेदः कथं स्यात्। यतो हि मीमांसायां तत्त्वज्ञानस्य निरूपणं वर्तते, तस्यापि तत्त्वज्ञानस्य यदि धर्मत्वम् अङ्गीक्रियेत तर्हि उत्तरमीमांसायामपि धर्मस्यैव विचारः कृतः भवति इति कृत्वा पूर्वमीमांसायाः यः विषयः धर्मः सः उत्तरमीमांसायां चिन्त्यते। यद्यत् तत्र चिन्त्यते आत्मतत्त्वज्ञानादिविषये तद् सः सर्वोऽपि धर्मः एव अस्ति इति कृत्वा पुनः पूर्वमीमांसाविषयत्वम् उत्तरमीमांसायां सङ्करितं भवति किल इत्येवं जिज्ञासायमुच्यते। ब्रह्मणः वेदबोधितश्रेयस्त्वावच्छिन्नसाधनताकत्वाभावेन वेदबोधितश्रेयस्साधनत्वं ब्रह्मणः नास्ति इति कृत्वा धर्मत्वं ब्रह्मणः नास्ति। ब्रह्मज्ञानस्य धर्मत्वं भवतु, ब्रह्मणस्तु धर्मत्वं नास्ति इति कृत्वा तादृशब्रह्मप्रतिपादकत्वेन ब्रह्ममीमांसायाः धर्ममीमांसातः भेदः वक्तुं शक्यते। अतः वेदबोधित यत् श्रेयः स्वर्गादिः, स्वर्गः, पुत्रः, पशुः इत्येवं रूपेण यद्यत् श्रेयः तादृशश्रेयस्त्वावच्छिन्नसाधनत्वं ब्रह्मणि वेदेन न बोधितमस्ति। अतः वेदबोधितश्रेयस्त्वावच्छिन्नसाधनत्वं यागादिषु वर्तते, ब्रह्मणि तु नास्ति। अतः ब्रह्मणः धर्मत्वं नास्ति। तस्मात् यः न धर्मः ब्रह्म तत्प्रतिपादकत्वं ब्रह्ममीमांसायाः अस्ति इति कृत्वा धर्म अतिरिक्तप्रतिपादकत्वम् अस्ति। अतः ब्रह्ममीमांसायाः धर्ममीमांसातः भेदः स्वरसतः वक्तुं शक्यते। एवम् आशयेन ब्रह्मज्ञानेपि धर्मलक्षणस्य समन्वयः इष्यते। अत्र अतिव्याप्तिशङ्का न कर्तव्या इत्यभिप्रायेण वस्तुतस्तु ग्रन्थः उक्तः तस्य ध्यानं। वस्तुतस्तु तत्त्वज्ञानस्य अलक्ष्यत्वम् अप्रामाणिकं, तत्रापि धर्मत्वस्य सर्वसम्मतत्वात्। पूर्वं तत्त्वज्ञानस्य अलक्ष्यत्वम् अभिप्रेत्य बलादिकं दत्तं तदप्रामाणिकमस्ति, अलक्ष्यत्वमेव नेष्यते। किमर्थं? तत्रापि धर्मत्वस्य सर्वसम्मतत्वात् पूर्वोक्तरीत्या धर्मत्वम् इष्यते एव। किञ्च विधिपदघटितधर्मलक्षणं न युक्तं, तत्र दोषाणां पूर्वमेव उपन्यासादित्याशयेन आह।
पूर्वं विधिपदघटितधर्मलक्षणं कृतं न्यायमतानुरोधेन यदा विचारः कृतः एकविंशतिदुःखध्वंसरूपः मोक्षः तादृश तत्त्वज्ञानजन्यः इत्यादि मतनिरूपणकाले विधिबोधितत्वं देयमित्येवं तत्र आगतमासीत्। तत्र विधिपदघटितधर्मलक्षणं यदि उच्यते तर्हि पार्थसारथि मते यद्यद्दूषणमुक्तं पूर्वं व्याख्याने तानि दूषणानि अस्मिन्नपि मते सम्भवन्ति इति कृत्वा अत्र अनुपपत्तिरस्ति। अतः तत्र दोषाणां पूर्वमेव उपन्यासात् पार्थसारथिमिश्रमते आपादितानां दोषाणां अस्मिन्नपि मते आपत्तिः स्यात्। अतः पूर्वमेव उपन्यासः अस्माभिः कृतः। अतः इदं लक्षणं विधिपदघटितं धर्मलक्षणं न युज्यते इत्यपि आशयः अस्ति इति कृत्वा वस्तुतस्तु पक्षः आरब्धः। वस्तुतस्तु इति याज्ञवल्क्यस्मृतिमुदाहरति अयन्तु परमो धर्मः इति। अयन्तु परमो धर्मो यद्योगेन आत्मदर्शनमिति याज्ञवल्क्यस्मृतौ अस्ति। तस्य पूर्वार्धम् इज्याचारदयाहिंसा दानस्वाध्यायकर्मणाम् अयन्तु परमो धर्मः यद्योगेनात्मदर्शनम्। इज्या यागः आचारः यागसम्बन्ध्याचारः पृथक् आचारो वा दया अहिंसा दानं स्वाध्यायः एतेषां कर्मणां मध्ये यद्योगेन आत्मदर्शनमस्ति अयन्तु परमः धर्मः अस्ति इत्येवं श्लोकस्य अर्थः। आत्मदर्शनमित्यत्र दर्शनशब्दः भावल्युडन्तः ज्ञानपरः। तत्र दृशिर् प्रेक्षणे इति धातोः ल्युट् प्रत्यये अनादेशे दर्शनम् इति रूपं निष्पद्यते। ल्युट् प्रत्ययस्य करणे बाहुल्येन प्रयोगो दृश्यते इति कृत्वा ज्ञानस्य करणं दर्शनमिति शब्दस्य ज्ञानस्य करणम् इत्यर्थः स्यात्, न तु ज्ञानमित्यर्थः। शब्दमर्यादयैव ल्युट् प्रत्ययः वर्तते इति कृत्वा ज्ञानकरणमिति स्यात्। स तु अर्थः अत्र न विवक्षितः इति वक्तुम् आत्मदर्शनमित्यत्र दर्शनशब्दः भावल्युडन्तः ज्ञानपरः। अत्रत्य विद्यमानः यः ल्युट् प्रत्ययः अस्ति सः करणे नास्ति अपि तु भावे वर्तते। तर्हि भावश्चेत् धात्वर्थः एव ल्युट् इत्यस्याप्यर्थः। तस्मात् दर्शनमित्यत्र ज्ञानमित्येव अर्थः इत्येवम्। अतः ज्ञानकरणमित्यर्थः दर्शनशब्देन न ग्राह्यः अपि तु ज्ञानमेव ग्राह्यम्। आत्मदर्शनमित्यस्य तर्हि कः अर्थः भवति इति चेत् आत्मज्ञानमित्यर्थः। आत्मदर्शनं नाम आत्मज्ञानम्। परमः धर्मः इत्यस्ति, परमः इत्यस्य उत्कृष्टः धर्मः इति तदर्थः। तदाह ज्ञानेऽपि इति ज्ञानेऽपि धर्मशब्दप्रयोगः अत्र दृश्यते। तस्मात् तत्र अतिव्याप्तिरिति नाम अलक्ष्यत्वमिति नास्ति, लक्ष्यत्वमेव अस्ति इति तस्य धर्मत्वेऽपि नक्षते। दर्शनशब्दः करणल्युडन्तः इत्याशयेन शङ्कते न चेति। न च तत्रत्य दर्शनशब्दः ध्यानपरः। ज्ञानजनकं ध्यानं तादृश आत्मज्ञानजनकं ध्यानं सः दर्शनशब्दः करणल्युडन्तो भवतु, तेन ध्यानपरत्वं वक्तुं शक्यते इति। पश्यन्ति अनेन इति दर्शनं। तत्र करणल्युडन्तत्वद्योतनार्थम् अनेन इति विग्रहः प्रदर्शितः। पश्यन्त्यनेन इति दर्शनं। दर्शनज्ञानसाधनम् इत्याशयेनाः ध्यानक्रियापरः इति। दर्शनशब्दस्य ध्यानपरः इत्येवमस्ति, ध्यानक्रियापरः इति। अयम् अंशः कथं लभ्यते? करणे ल्युडन्तत्वम् अङ्गीकृत्य दर्शनरूपं यत् ज्ञानं तत् साधनं दर्शनशब्दस्य अर्थः भवतु इति ध्यानक्रियापरः। तथा च सविकल्पकसमाध्यन्तेन योगेन आत्मदर्शनसाधनभूतः निर्विकल्पकसमाधिरेव आत्मदर्शनशब्देन अभिधीयते। तत्र योगेन आत्मदर्शनमित्यस्ति। योगशब्दस्य तर्हि कः अर्थः ग्राह्यः इति चेत् सविकल्पकसमाधिः। सविकल्पकसमाधिरेव अत्र ग्राह्यः। सविकल्पकसमाधिर्नाम एकस्मिन् विषये मनसः स्थिरीभावः। यतोहि तत्र विकल्पः अस्ति, एकस्मिन् विषयस्तु भासते। अतः तादृश एकमात्रविषयकज्ञानसन्ततिः इत्येवं वक्तुं शक्यते। तादृशः यः समाधिपदार्थः अस्ति, समाधिर्यः वर्तते, तादृशसमाधिरेव अत्र योग सविकल्पकसमाधिरेव योगशब्देन ग्राह्यः। तेन योगेन यद्योगेन आत्मदर्शनं नाम सविकल्पकसमाधिरूपयोगेन
दर्शनं नाम आत्मज्ञानसाधनीभूतं ध्यानं सम्भाव्यम् तत्र दर्शनसाधनीभूतं किम् इत्थम् आत्मदर्शनसाधनभूतः निर्विकल्पकसमाधिरेव आत्मदर्शनशब्देन अभिधीयते। तद् दर्शनशब्देन ज्ञानसाधनमित्यर्थः उक्तः। आत्मज्ञानसाधनीभूतं किम् इति चेत् निर्विकल्पकसमाधिः तत्र विषयाणां तथा अवभासो नास्ति इति विषयान्तराणाम् अवभासो नास्ति इति तादृशनिर्विकल्पकसमाधिः आत्मदर्शनशब्देन करणल्युडन्तेन अभिप्रेतः अस्ति इति। तदेव आत्मदर्शनसाधनीभूतः निर्विकल्पकसमाधिः आत्मदर्शनशब्देन अभिधीयते। अयञ्च समाधिः यद् आत्मदर्शनशब्दस्य अर्थः सः सविकल्पकसमाधिरूपयोगेन जायते इति कृत्वा योगेन आत्मदर्शनमिति उपपादयितुं शक्यते इत्यभिप्रायेण व्याख्यानं कृतम्। अतस्तस्यैव धर्मत्वं न आत्मज्ञानस्य इति भावः। तर्हि इदं वाक्यं यत् प्रदिष्टं तदन्यथापि नेतुं शक्यते। अन्यथा नेतुं शक्यते नाम निर्विकल्पकसमाधिरूपध्यानपरत्वेनापि नेतुं शक्यते। अतः ध्यानस्यैव अत्र धर्मत्वम् उक्तं, ज्ञानस्य धर्मत्वं नोक्तं। तर्हि कथं तत्र तस्य धर्मत्वस्य अतिव्याप्तिर्नास्ति इत्युच्यते, अलक्ष्यत्वं नास्ति इति कथमुच्यते इति शङ्का। तद्दूषयति लक्षणायाम् इति लक्षणायां प्रमाणाभावादित्यग्रे ग्रन्थः तद्दूषयति। मानाभावादिति निर्विकल्पकसमाध्यन्तयोगः एव योगशब्देन बोध्यते। तादृशयोगशब्दस्य ध्यानपरत्वे लक्षणा स्वीकार्या भवति। तत्र प्रमाणं प्रयोजनं वा नास्ति इति भावः इति। तत्र निर्विकल्पकसमाध्यन्तयोगः एव योगशब्दस्य योगश्चित्तवृत्तिनिरोधः एकापि वृत्तिर्नास्ति इति अभिप्रायः। सविकल्पकसमाधौ तु एका काचन वृत्तिः भविष्यति। यतोहि विकल्पः अस्ति, विकल्पः वर्तते चेत् सविकल्पकसमाधिरित्युच्यते। तर्हि एका काचन वृत्तिरस्ति इत्येव तत्र भवति। तर्हि सर्वासां वृत्तीनां निरोधो न जातः इत्येव वक्तव्यम्। अतः अयं योगः एव न निष्पन्नः अस्ति इति। अतः निर्विकल्पकसमाधिरेव योगः। अत्र अत्यन्तवृत्तिनिरोधः अस्ति। चित्तानां यावत्यः वृत्तयः तासां सर्वासां वृत्तीनां निरोधः एव योगः निर्विकल्पकसमाधौ एव सम्भाव्यते इति कृत्वा तादृशसमाध्यन्तयोगः एव योगशब्दस्य मुख्यः अर्थः। योगशब्देन अयं मुख्यः अर्थः प्रतीयते। तादृशयोगशब्दस्य ध्यानपरत्वे लक्षणा स्वीकार्या इति कृत्वा ततः इदानीं ध्यानपरत्वे इत्याद्यपेक्षया ध्यानपरत्वं योगशब्दस्य ध्यानपरत्वं पूर्वं नोक्तं, दर्शनशब्दस्य ध्यानपरत्वम् उक्तं। योगशब्देन निर्विकल्पकसमाधिः न अपि तु सविकल्पकसमाधिरर्थः इत्येवम् उक्तम्। अतः तत्र तादृशयोगशब्दस्य ध्यानपरत्वमित्यस्य तादृशयोगशब्दस्य सविकल्पकसमाधिपरत्वे तत्र लक्षणा स्वीकार्या स्यादित्येवम्। यतोहि योगशब्दस्य मुख्यः अर्थः अस्ति निर्विकल्पकसमाधिः। तत्र इदानीं लक्षणया सविकल्पकसमाधिः बोद्धव्यः अस्ति इति लक्षणा स्यात्। तत्र प्रमाणं प्रयोजनं वा नास्ति इति भावः। तादृशलक्षणायां किञ्चित् प्रमाणं नास्ति। पूर्वोक्तरीत्या अन्वयानुपपत्तिर्वा इत्यादि किञ्चित् नास्ति, तात्पर्यानुपपत्तिर्वा नास्ति, प्रयोजनमपि नास्ति। एवं लक्षणां स्वीकृत्य अर्थान्तरनिरूपणे किञ्चित् प्रयोजनमस्ति इत्येवमपि नास्ति इति कृत्वा तदेव मानाभावादित्येवं तत्र निरूपितम्। अग्रे ध्याने चित्तवृत्तिनिरोधरूपमुख्ययोगजन्यत्व असम्भवाच्च इति पङ्क्तिः। तस्य पङ्क्तेः अवतरणिका। वस्तुतः ध्याने योगजन्यत्वमेव न सम्भवति इत्याह ध्यानेति। यतोहि योगश्चित्तवृत्तिनिरोधः इति पातञ्जलसूत्रे योगशब्दस्य चित्तवृत्तिनिरोधः इत्यर्थः। तर्हि ध्याने योगजन्यत्वं न अपि च योगजनकत्वमेव अस्ति, विपरीतमेव भवति। अतः योगेन आत्मदर्शनं, योगेन आत्मध्यानमित्याद्यंशः वक्तुं न शक्यते। अत्र सर्वत्र किं प्रमाणम् इति चेत् पातञ्जलसूत्रमेव प्रमाणं। योगश्चित्तवृत्तिनिरोधः इति पातञ्जलसूत्रमस्ति। तत् सूत्रमाश्रित्य उक्तं चित्तवृत्तिनिरोधरूपमुख्ययोगजन्यत्वस्य। चित्तवृत्तिनिरोधरूपमुख्ययोगः इत्यादि पङ्क्तिः पातञ्जलसूत्रं मनसि निधाय अस्ति इति। मुख्ययोग इति तत्र मुख्ययोगजन्यत्व असम्भवाच्च इति। मुख्ययोग इति क्रियात्वावच्छिन्नप्रतियोगिताकध्वंसेन
क्रियारूपध्यानस्य अनुत्पादनादित्यर्थः। योगो नाम कः इति चेत् क्रियात्वावच्छिन्नप्रतियोगिताकध्वंसः। तत्र चित्तवृत्तिनिरोधः। एकापि वृत्तिर्नापेक्षते। सर्वासां वृत्तीनां क्रियाणां मानसिकक्रियाणां नाशः अपेक्षते इति। क्रियात्वावच्छिन्नप्रतियोगिताकध्वंसः। मानसिकी या क्रिया सर्वासां क्रियाणां नाशः अपेक्षते। अतः क्रियात्वावच्छिन्नमित्यनेन सर्वासां क्रियाणां नाशः तत्प्रतियोगिकध्वंसः अपेक्षते। तादृशध्वंसः एव योगः, वृत्तिनिरोधरूपः। तर्हि ध्याने तु मानसिकी क्रिया काचन भवति। अतः क्रियारूपध्यानस्य अनुत्पादनात् सर्वासां क्रियाणां ध्वंसेन क्रियारूपं ध्यानं कथम् उत्पादयितुं शक्यते? नैव शक्यते। यतोहि काचन क्रिया अस्ति चेत् सर्वासां क्रियाणां ध्वंसः इति न भवति। अतः क्रियात्वावच्छिन्नप्रतियोगिताकध्वंसस्य क्रियारूपध्यान अनुत्पादनादित्यर्थः। अतः मुख्ययोगजन्यत्वासम्भवादित्यस्य अयमर्थः। न च ध्यानातिरिक्तक्रियात्वावच्छिन्नध्वंसः गृह्यते इति वाच्यं सङ्कोचकाभावात्। अत्र क्रियात्वावच्छिन्नप्रतियोगिताकध्वंसः योगशब्दस्य नार्थः, अपि तु ध्यानं त्यक्त्वा अन्याः याः क्रियाः वर्तन्ते तासां ध्वंसः भवति। अयमेव अंशः सविकल्पकसमाध्यन्तेन योगेन इत्यंशेन तत्र पूर्वमुक्तः अस्ति। ध्यानं त्यक्त्वा अन्याः काचन क्रियाः वर्तन्ते, याः मानसिक क्रियाः वर्तन्ते, सर्वासां मानसिकानां क्रियाणां ध्वंसः ध्यानातिरिक्तः। ध्यानं तु न अत्र ध्वंसप्रतियोगित्वेन विवक्ष्यते। अतः ध्यानक्रियायाः ध्वंसः न भवति, अपि तु अन्यासां क्रियाणां यः ध्वंसः अस्ति तदनुरोधेन ध्यानक्रिया उत्पद्यते। ध्यानं कदा कर्तुं शक्यते इति चेत् मानसिकव्यापारः अन्यः कश्चन नास्ति एव। ध्यानातिरिक्तमानसिकव्यापारः यदि नास्ति तर्हि ध्यानं स्वरसतः भवति इत्यभिप्राये। एवं वक्तुं शक्यते किल इति चेत् सङ्कोचकभावात्। अत्र योगशब्दस्य तथा सति सङ्कोचः स्वीकार्यस्य, योगेन इत्यत्र योगशब्दस्य सङ्कोचः स्वीकार्यस्य, तादृशसङ्कोचकं किञ्चित् नास्ति। अत्र सङ्कोचो ग्राह्य, अत्र सङ्कोचः इष्यते इत्यत्र किञ्चित् प्रमाणं नास्ति। यतोहि योगः कीदृशमर्थं बोधयति? क्रियात्वावच्छिन्नप्रतियोगिताकध्वंसं बोधयति। अत्र ध्यानातिरिक्तत्वं क्रियायां यदि दीयते, अत्र अयमंशः सङ्कुचितः स्यात्। तादृशसङ्कुचितार्थग्रहणे पूर्वोक्तया रीत्या तात्पर्यग्राहकं किञ्चित् नास्ति। तदेव सङ्कोचकभावादित्यनेन द्योतितम्। सङ्कोचकसत्त्वे अमुख्यतापत्तेः। यदि सङ्कोचकम् अस्ति इति कृत्वा सङ्कोचः स्वीक्रियते तर्हि योगशब्दस्य मुख्यार्थस्त्यक्तः स्यात्। न विधौ परशब्दार्थः इत्यादि न्यायः अस्ति। अतः मुख्यार्थः एव ग्राह्यः। इदानीं मुख्यार्थत्यागः स्यात्। एतदाशयेनैव उक्तं मुख्येति। अतः एव मुख्ययोगजन्यत्व असम्भवाच्च। गौणयोगजन्यत्वं वक्तुं शक्यते। गौणयोगः इत्यनेन तादृशध्यानातिरिक्तक्रियात्वावच्छिन्नध्वंसः इत्येवं रीत्या सविकल्पकसमाधिः इत्येवम् अङ्गीकृत्य तत्र वक्तुं शक्यते। परन्तु सतिसम्भवे मुख्यार्थः एव ग्राह्यः। मुख्यार्थे गृहीते अन्वयः अनुपपन्नः इति नास्ति। अतः तादृशमुख्यार्थः एव तत्र सङ्कोचकेपि किञ्चित् प्रमाणं नास्ति। अतः मुख्ययोगः एव योगशब्दस्य अर्थः। तथा सति तज्जन्यत्वं ध्याने वक्तुं न शक्यते इत्येवम्। अतः सङ्कोचकाभावात् सङ्कोचकसत्त्वे अमुख्यतापत्तेः एतदाशयेनैव मुख्येति इति तत्र अनुपपत्तिः प्रदर्शिता। तत्र ध्यानपरत्वं भवतु इत्येवं पक्षे अनुपपत्तिः प्रदर्शिता। भवतां मते तत्र योगशब्दस्य गौणत्वं स्यादित्येवं तत्र लक्षणायं किञ्चित् प्रमाणं नास्ति। अङ्गीक्रियते चेदपि सः अर्थः बाधितो भवति। तस्मात् अत्र मुख्यः अर्थः एव ग्राह्यः। दर्शनशब्दस्य ज्ञानमित्येव अर्थः। योगशब्दस्य निर्विकल्पकसमाध्यन्तः योगः एव अर्थः। तथा सति तादृशनिर्विकल्पकसमाध्यन्तेन योगेन आत्मज्ञानं भवति। इदञ्च आत्मज्ञानं परमः धर्मः इत्यत्र लक्ष्यत्वमेव आत्मज्ञानस्य प्रदर्शितमस्ति। तस्मात् तत्र अतिव्याप्तिशङ्का न युज्यते इत्येवं रूपेण अत्र अंशः प्रतिपादितः। इदानीं ज्ञाने विधिविषयत्वं कथं भवति? ब्रह्ममीमांसायाः धर्ममीमांसातः भेदः कथम् इत्यादीनां व्याख्यानम् अस्ति। ननु ब्रह्मज्ञानस्य धर्मत्वे ज्ञानविषयीभूतब्रह्मणोऽपि धर्मत्वापत्तिः इत्येवं रूपेण शङ्काव्याजेन निरूपणमस्ति। इदम् अग्रिमकक्षायां पश्यामः।
नमस्कारः।